माता की जय। श्री राम, जय श्री राम। भारत माता की, सनातन धर्म की। आगमार्थं तु देवानां गमनार्थं तु रक्षसां कुर्वे घण्टारवं तत्र देवताः क्वानलाञ्छनम्। ॐ श्रीमन्महागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ఓం. జ్యోతిష్ ప్రజ్వలన చేయాల్సిందిగా కోరుకుంటూ ఉన్నాను. శ్రీమాన్ తంగిరాల సత్యనారాయణ గారు మరియు శిష్యులు. ఓం జ్యోతిష్మతీం త్వా సాధయామి జ్యోతిష్కృతం త్వా సాధయామి జ్యోతిర్విదం త్వా సాధయామి భాస్పతీం త్వా సాధయామి జ్వలంతీం త్వా సాధయామి మల్మలా భవంతీం త్వా సాధయామి దీప్యమానాన్ త్వా సాధయామి రోచమానాన్ త్వా సాధయామ్యజస్రాన్ త్వా సాధయామి బృహజ్యోతిషం త్వా సాధయామి బోధయంతీం త్వా సాధయామి జాగ్రతీం త్వా సాధయామి ఉద్దీప్యస్మజాతవేదోపఘ్నన్నిరృతిం మమ పశుగుశ్చ మహ్యమావహ జీవనం చ దిశో దిశ మానో హిగుంసీజ్జాతవేదో గామశ్వం పురుషం జగత్ అబిభ్రదగ్న ఆగహి శ్రియామా పరిపాతయ. భోదీపదేవీ రూపత్వం కర్మ సాక్షీహ్య విఘ్నకృత యావత్ పూజా సమాప్తి స్యాత్ తావత్ త్వం సుస్థిరా భవ. దీపానికి బొట్లు పెట్టి అక్షతలు పువ్వులు వేసి నమస్కారం చేసుకోండి. దీపదేవతాభ్యో నమః. సర్వోపచార పూజాం సమర్పయామి. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనః శృణ్వన్నోతిభిः సీదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామావిత్ర్యావతు. గురుర్బ్రహ్మా గురుర్విష్ణుర్గురుర్దేవో మహేశ్వరః గురుః సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. ఎంతో మహిమాన్వితమైనటువంటి వసంత పంచమి సందర్భంగా మనం సరస్వతి పూజ చేసుకుంటూ ఉన్నామండి. ఇందాక శ్రీమాన్ అమోఘ దేశపతి గారు భారత్ మాతాకి జై అని చెప్పడం ద్వారా ఈ కార్యక్రమాన్ని ప్రారంభించారు. భారతదేశం భారత మాత అని మనం అంటాం. ఇందులో ఒక రహస్యం ఉందండి. ఏమిటనంటే భారతి అంటే సరస్వతి, భారత్ మాత అనంటే కనుక ఈ యొక్క భూమి సరస్వతికి నిలయం, జ్ఞానానికి నిలయం. అటువంటి సరస్వతికి నిలయమైనటువంటి సత్యలోకం వంటి భారతదేశంలో వసంత పంచమి నాడు మనం మహిమాన్వితమైన సరస్వతి పూజ చేసుకుంటూ ఉన్నాం. వసంత పంచమి, శ్రీ పంచమి అని కూడా అంటారు. ఆ యొక్క పూజను మనం ఇప్పుడు ప్రారంభించుకుందాం. భక్తి శ్రద్ధలతో నిశ్శబ్దంగా అందరూ కూడా ఆ మంత్ర పఠనాన్ని వింటూ పూజను దర్శనం చేసుకోండి. ఓం యశివో నామ రూపాభ్యాం యా దేవీ సర్వమంగళా తయో సంస్మరణాత్ పుంసాం సర్వతో జయమంగళం. శుక్లాం వరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. తదేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ లక్ష్మీపతే ఘ్రియుగం స్మరామి. యత్ర యోగేశ్వరః కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిర్ధ్రువాణి తిర్మతిర్మమ. స్మృతే సకల కళ్యాణ భాజనం యత్ర జాయతే పురుషస్తమజం నిత్యం వ్రజామి శరణం హరిం. సర్వదా సర్వకార్యేషు నాస్తి తేషామమంగళం येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः. लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः. येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां. लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्. सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते. श्रीलक्ष्मीनारायणाभ्यां नमः. श्रीवाणीश्वराभ्यां नमः. श्रीवाणीहिरण्यगर्भाभ्यां नमः. श्रीशचीपुरन्दराभ्यां नमः. श्री अरुन्धती वसिष्ठाभ्यां नमः. श्रीसीतारामाभ्यां नमः. सर्वेभ्यो महाजनेभ्यो नमः. अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः. पुण्डरीकाक्ष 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 आचम्या ॐ केशवाय नमः. आचम्या ॐ केशवाय नमः. ॐ नारायणाय नमः. ॐ माधवाय नमः. ॐ गोविन्दाय नमः. ॐ विष्णवे नमः. ॐ मधुसूदनाय नमः. ॐ त्रिविक्रमाय नमः. ॐ वामनाय नमः. ॐ श्रीधराय नमः. ॐ हृषीकेशाय नमः. ॐ पद्मनाभाय नमः. ॐ दामोदराय नमः. ॐ सङ्कर्षणाय नमः. ॐ वासुदेवाय नमः. ॐ प्रद्युम्नाय नमः. ॐ अनिरुद्धाय नमः. ॐ पुरुषोत्तमाय नमः. ॐ अधोक्षजाय नमः. ॐ नारसिंहाय नमः. ॐ अच्युताय नमः. ॐ जनार्दनाय नमः. ॐ उपेन्द्राय नमः. ॐ हरये नमः. ॐ श्रीकृष्णाय नमः. ॐ श्रीकृष्णपरब्रह्मणे नमो नमः. उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्म समारभे. అందరూ ప్రాణాయామం చేసుకోండి. విద్యార్థులందరూ కూడా మమ అనండి. మమ ఉపాత్త సమస్త దురితక్షయద్వారా శ్రీ పరమేశ్వరముద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోరాజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్ధే శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन प्रभवादिषष्टि संवत्सराणां मध्ये श्री क्रोधिनाम संवत्सरे उत्तरायणे शिशिर ऋतौ माघमासे शुक्लपक्षे चतुर्थ्याम परिपञ्चम्यां तिथौ भानुवासरे उत्तराभाद्र नक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थम्. అందరూ కూడా మీ మీ గోత్రాలు నక్షత్రాలు పేర్లు చెప్పుకోండి. విద్యార్థులు కూడా మీకు తెలిస్తే కనుక. మీ గోత్రం పేరు చెప్పుకోండి, లేకపోతే మీ పేరు చెప్పుకోండి అమ్మవారికి. మనం ఈ యొక్క సరస్వతి పూజ విద్యార్థుల కోసము అని చేస్తున్నప్పటికీ కూడా కేవలం సరస్వతి అని అంటే విద్యార్థులకు మాత్రమే, మాకు పని లేదు అని ఎవ్వరూ అనుకోవాల్సిన పని లేదు. మనిషి మరణించేంత వరకు కూడా ఏదో ఒక రకంగా మనకు విద్య అవసరం పడుతూనే ఉంటుంది. కావున సరస్వతి అనుగ్రహం అనేటటువంటిది ప్రతి మనిషికి ఉండాలి, ప్రతి జీవికి కూడా ఉండాలి. అందువల్ల అందరూ కూడా మీ మీ గోత్రాలు నక్షత్రాలు పేర్లు చెప్పుకోండి, సంకల్పం చెప్పుకుందాం. సంకల్పం చెప్పుకోండి. మమ అస్మాకం సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం శ్రీ సరస్వతి దేవ్యాః అనుగ్రహ ప్రసాద సిద్ధ్యర్థం తద్వారా సకల విద్యా సంపత్ ప్రాప్త్యర్థం విద్యా అభివృద్ధ్యర్థం విద్యాయాం విద్యా ఆర్జన విషయే ఆగమిత సమస్త విఘ్న నివారణార్థం బుద్ధిశక్తి ధారణాశక్తి అభివృద్ధ్యర్థం సమస్త సన్మంగళ అవాప్త్యర్థం ఆచార్య శ్రీ గురు ముఖేన దేవ్యాః శ్రీ సరస్వత్యాః పూజాం కారయిష్యే. తదంగ కలశారాధనం కరిష్యే. కలశం గంధపుష్పాక్షతైరభ్యర్చ్య హస్తేనాచ్ఛాద్య ఓం కలశస్య ముఖే విష్ణుః కంఠే రుద్రः సమాశ్రితः మూలే తత్ర స్థితో బ్రహ్మా మధ్యే మాతృగణాः స్మృతాः కుక్షౌ సాగరాः సర్వే సప్తద్వీపా వసుంధర ఋగ్వేదోథ యజుర్వేదः సామవేదో హ్యథర్వణः అంగైశ్చ సహితాः సర్వే కలశాంబు సమాశ్రితాः. ఓం ఆ కలశే ఏషు ధావతి పవిత్రే పరీషిచ్యతే ఉక్థైర్యజ్ఞేషు వర్ధతే आपो वा इदगुं सर्वं विश्वाभूतान्यापः प्राणा वा आपः पशव आपो नमापो मृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागुस्यापो ज्योतिगुस्यापो यजोगुस्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः सुवराप ॐ गंगे च यमुने कृष्णे गोदावरि सरस्वती नर्मदे सिन्धु कावेरि जलेऽस्मिन् सन्निधिं कुरु। आयान्तु देवी पूजार्थं दुरितक्षयकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवीम् आत्मानं च सम्प्रोक्ष्य। ओम नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। श्रीमन्महागणाधिपतये नमो नमः। प्रार्थना नमस्कारं समर्पयामि। ओम सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। ओम या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रान्विता या वीणा वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। ओम घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकान् हस्ताब्जैर्दधतीं घनान्तविलसत् शीतांशुतुल्यप्रभां। गौरी देह समुद्भवान् त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् विद्याप्रदायै श्री सरस्वत्यै नमः। ध्यायामि ध्यानं समर्पयामि। ॐ इयमाददाद्रभसवृणच्युतं दासंवत्र्यश्वाय दाशुषे याशस्वन्तमाचखादा आवसं पणिन्ता ते दात्राणि तविषा सारस्वती श्री सरस्वत्यै नमः। आवाहयामि। ॐ इयं शुष्मेभिर्विसखा एवारुजत्सानो गिरीणान्ताभिषेभिरूर्मिभिः पारावतघ्नेमवासे सुवृक्तिभिः सरस्वतीमाविवासे मथीतिभिः। श्री विद्याप्रदायै सरस्वत्यै नमः। आवाहयामि। ॐ सरस्वती देवनिदो निबर्हय प्रजां विश्वस्य प्रसायस्य मायिनाः उत क्षितिभ्यो वनीरविन्दो विषमेभ्यो अस्रवो वाजिनीवती। श्री विद्याप्रदायै सरस्वत्यै नमः। पादारविन्दयोः पाद्यं समर्पयामि। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामावित्र्यावतु। श्री विद्याप्रदायै सरस्वत्यै नमः। हस्तयोः अर्घ्यं समर्पयामि। ॐ यस्त्वा देवी सरस्वत्युपब्रूते धने हिते इन्द्रन्न वृत्रतूर्ये। श्री विद्याप्रदायै सरस्वत्यै नमः। मुखे शुद्ध आचमनीयं समर्पयामि। ॐ त्वं देवी सरस्वत्यवावाजेषु वाजिनी रदा आपूषे वानस्सनिं। स्नानम्। ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वश्यवतमो रसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वथ आपो जनयथातनः। श्री विद्याप्रदायै सरस्वत्यै नमः। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। कुतस्यानः सरस्वती घोरा हिरण्यवर्तनिः वृत्रघ्ने वष्टिसुष्टुतिम्। श्री विद्याप्रदायै सरस्वत्यै नमः। वस्त्रयुग्मं समर्पयामि। ॐ यस्या अनन्तो अह्रूतस्त्वेषश्चारिष्णुरर्णवः अमश्चरातिरोरुवत्। श्री विद्याप्रदायै सरस्वत्यै नमः। उपवीतं समर्पयामि। ॐ सा नो विश्वा अतिद्विषस्वसृरन्यारतावारी अतन्नहे एव सूर्याः। श्री विद्याप्रदायै सरस्वत्यै नमः। दिव्यश्रीचन्दनं समर्पयामि। ॐ उत नः प्रिया प्रियासु सप्तस्वासासु दुष्टा सरस्वती स्तोम्या आभूत्। श्री विद्याप्रदायै सरस्वत्यै नमः। पुष्पमालां पुष्पाणि च समर्पयामि। पुष्पैः पूजयामि। ఇప్పుడు సరస్వతి అమ్మవారి అష్టోత్తరం జరుగుతుంది. అందరూ కూడా సరస్వత్యై నమః అని చెప్పుకుంటూ ఉండండి. ఓం సరస్వత్యై నమః. ఓం సరస్వత్యై నమః. ఓం మహాభద్రాయై నమః. ఓం మహామాయాయై నమః. ఓం వరప్రదాయై నమః. ఓం శ్రీప్రదాయై నమః. ఓం పద్మనిలయాయై నమః. ఓం పద్మాక్ష్యై నమః. ఓం పద్మవక్త్రాయై నమః. ఓం శివానుజాయై నమః. సరస్వత్యై నమః. పుస్తకభృతే నమః. సరస్వత్యై నమః. జ్ఞానముద్రాయై నమః. సరస్వత్యై నమః. బ్రహ్మాయై నమః. సరస్వత్యై నమః. పరాయై నమః. సరస్వత్యై నమః. కామరూపాయై నమః. సరస్వత్యై నమః. మహావిద్యాయై నమః. సరస్వత్యై నమః. ఓం మహాపాతకనాశిన్యై నమః. సరస్వత్యై నమః. ఓం మహాశ్రయాయై నమః. సరస్వత్యై నమః. ఓం మాలిన్యై నమః. సరస్వత్యై నమః. మహాభోగాయై నమః. సరస్వత్యై నమః. మహాభుజాయై నమః. సరస్వత్యై నమః. మహాభాగాయై నమః. సరస్వత్యై నమః. మహోత్సాహాయై నమః. సరస్వత్యై నమః. దివ్యాంగాయై నమః. సరస్వత్యై నమః. సురవందితాయై నమః. సరస్వత్యై నమః. మహాకాళ్యై నమః. సరస్వత్యై నమః. మహాపాశాయై నమః. సరస్వత్యై నమః. మహాకారాయై నమః. సరస్వత్యై నమః. మహాంకుశాయై నమః. సరస్వత్యై నమః. పీతాయై నమః. సరస్వత్యై నమః. విమలాయై నమః. सरस्वत्यै नमः। विश्वायै नमः। सरस्वत्यै नमः। विद्युन्मालायै नमः। सरस्वत्यै नमः। वैष्णव्यै नमः। सरस्वत्यै नमः। चन्द्रिकायै नमः। सरस्वत्यै नमः। चन्द्रवदनायै नमः। सरस्वत्यै नमः। चन्द्रलेखाविभूषितायै नमः। सरस्वत्यै नमः। ॐ सावित्र्यै नमः। सरस्वत्यै नमः। सुरसायै नमः। सरस्वत्यै नमः। देव्यै नमः। सरस्वत्यै नमः। दिव्यालङ्कारभूषितायै नमः। सरस्वत्यै नमः। ॐ वाग्देव्यै नमः। सरस्वत्यै नमः। वसुधायै नमः। सरस्वत्यै नमः। तीव्रायै नमः। सरस्वत्यै नमः। महाभद्रायै नमः। सरस्वत्यै नमः। महाबलायै नमः। सरस्वत्यै नमः। भोगदायै नमः। सरस्वत्यै नमः। भारत्यै नमः। सरस्वत्यै नमः। भामायै नमः। सरस्वत्यै नमः। गोविन्दायै नमः। सरस्वत्यै नमः। गोमत्यै नमः। सरस्वत्यै नमः। शिवायै नमः। सरस्वत्यै नमः। जटिलायै नमः। सरस्वत्यै नमः। विन्ध्यवासायै नमः। सरस्वत्यै नमः। विन्ध्याचलविराजितायै नमः। सरस्वत्यै नमः। चण्डिकायै नमः। सरस्वत्यै नमः। वैष्णव्यै नमः। सरस्वत्यै ब्राह्म्यै नमः। सरस्वत्यै नमः। ब्रह्मज्ञानैकसाधनायै नमः। सरस्वत्यै नमः। सौदामिन्यै नमः। सरस्वत्यै नमः। सुधामूर्त्यै नमः। सरस्वत्यै नमः। सुभद्रायै नमः। सरस्वत्यै नमः। सुरपूजितायै नमः। सरस्वत्यै नमः। सुवासिन्यै नमः। सरस्वत्यै नमः। सुनासायै नमः। सरस्वत्यै नमः। विनिद्रायै नमः। सरस्वत्यै नमः। पद्मलोचनायै नमः। सरस्वत्यै नमः। विद्यारूपायै नमः। सरस्वत्यै नमः। विशालाक्ष्यै नमः। सरस्वत्यै नमः। ब्रह्मजायायै नमः। सरस्वत्यै नमः। महाफलायै नमः। सरस्वत्यै नमः। त्रयीमूर्त्यै नमः। सरस्वत्यै नमः। त्रिकालज्ञायै नमः। सरस्वत्यै नमः। त्रिगुणायै नमः। सरस्वत्यै नमः। शास्त्ररूपिण्यै नमः। सरस्वत्यै नमः। शुभासुरप्रमथिन्यै नमः। सरस्वत्यै नमः। शुभदायै नमः। सरस्वत्यै नमः। स्वरात्मिकायै नमः। सरस्वत्यै नमः। रक्तबीजनिहन्त्र्यै नमः। सरस्वत्यै नमः। चामुण्डायै नमः। सरस्वत्यै नमः। अम्बिकायै नमः। सरस्वत्यै नमः। प्रहरणायै नमः। सरस्वत्यै नमः। धूम्रलोचनमर्दनायै नमः। ॐ सर्वदेवस्तुतायै नमः। सरस्वत्यै नमः। सौम्यायै नमः। सरस्वत्यै नमः। सुरासुरनमस्कृतायै नमः। सरस्वत्यै नमः। कालरात्र्यै नमः। सरस्वत्यै नमः। कलाधारायै नमः। सरस्वत्यै नमः। सौभाग्यदायिन्यै नमः। सरस्वत्यै नमः। वाग्देव्यै नमः। सरस्वत्यै नमः। वरारोहायै नमः। सरस्वत्यै नमः। वाराह्यै नमः। सरस्वत्यै नमः। पारिजासनायै नमः। सरस्वत्यै नमः। चित्राम्बरायै नमः। सरस्वत्यै नमः। चित्रगन्धायै नमः। सरस्वत्यै नमः। चित्रमाल्यविभूषितायै नमः। सरस्वत्यै नमः। कान्तायै नमः। सरस्वत्यै नमः। कामप्रदायै नमः। सरस्वत्यै नमः। वन्द्यायै नमः। सरस्वत्यै नमः। विद्याधरसुपूजितायै नमः। सरस्वत्यै नमः। श्वेताननायै नमः। सरस्वत्यै नमः। नीलभुजायै नमः। सरस्वत्यै नमः। चतुर्वर्गफलप्रदायै नमः। सरस्वत्यै नमः। चतुराननसाम्राज्यायै नमः। सरस्वत्यै नमः। रक्तमध्यायै नमः। सरस्वत्यै नमः। निरञ्जनायै नमः। सरस्वत्यै नमः। शासनायै नमः। सरस्वत्यै नमः। नीलजङ्घायै नमः। सरस्वत्यै नमः। विष्णुशिवात्मिकायै नमः। सरस्वत्यै नमः। श्रीमहासरस्वत्यै नमः। अष्टोत्तरशतनामार्चनं समर्पयामि। ॐ आपपृषे पार्थिवान्युरुरजो अन्तरिक्षं सरस्वती निदस्पातु। श्री विद्याप्रदायै सरस्वत्यै नमः। दिव्यधूपमाघ्रापयामि। ॐ त्रिषधस्था सप्तधा आतुः पञ्च जाता वर्धयन्ति वाजे वाजे हव्या आभूत्। श्री विद्याप्रदायै सरस्वत्यै नमः। साक्षात् दीपं सन्दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। ॐ प्रयामाहिम्ना महिना सुचेकीते द्युम्नेभिरन्या अपसामपस्ताम रथा इव बृहति विभ्वने कृतोपस्तुत्या चिकितुषा सरस्वती। सत्यं वर्तेन परिषिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि। श्री विद्याप्रदायै सरस्वत्यै नमः। विविधफलानि निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ ज्ञानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा। मध्ये मध्ये स्वादोदकं समर्पयामि। हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि, पुनराचमनीयं समर्पयामि। ॐ सरस्वत्यभिनो ने शिवस्योमापस्फरीः पया सामान आधाक जुषस्वानः सख्या वेश्या च मात्वत्क्षेत्राण्यराणानि गन्म। श्री विद्याप्रदायै सरस्वत्यै नमः। ताम्बूलं समर्पयामि। నీరాజనం. అమ్మవారికి మంగళహారతి జరుగుతూ ఉన్నది. అందరూ కూడా ఒక్కసారి లేచి నించుని మంగళహారతి దర్శనం చేసుకోండి. జయ సరస్వతి శారదే. सकल विद्या स्वामिनी तुम सकल शास्त्र विशारदे जय सरस्वती शारदे शारदे डुलत कुंडल श्रुतियुगलमे शुभ्रमौक्तिकमाळगलमे शीशरत्नकिरीटराजित निखिल जगौजियारदे जय सरस्वती शारदे शारदे देवी भगवती वेदमूर्ति हो प्रसन्ना प्रणत जनप्रति नाशकर ज्ञान जनपति शुद्ध बुद्ध विशारदे जय सरस्वती शारदे शारदे दिगंत वसंत जागृत हृदय कानन आज मुकुलित दिव्य वीणा करु सझंकृत जननी मोहनी वारदे जय सरस्वती शारदे शारदे। ओम या गुंगूर्यासीनी वाली या राकाया सरस्वती इंद्राणी मह्व ऊतये वरुणानीं स्वस्तये पर्याप्त्या अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति। श्री विद्याप्रदायै सरस्वत्यै नमः। दिव्यनीराजनं सन्दर्शयामि। नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि। అందరికీ హారతి ఇచ్చేసేయండి. మంత్రపుష్పం మొత్తం అందరికీ ఇస్తాను. మాతా మహారాజ్ఞీకి మంత్రపుష్పం. అందరూ పువ్వులు తీసుకోండి. ఓం పావకానః సరస్వతీ వాజేభిర్వాజినీవతి యజ్ఞం వష్టు ధియా వాసుః చోదయిత్రీ సునృతానాం చేతంతి సుమతీనాం యజ్ఞం దాధే సరస్వతీ మహో అర్ణः సరస్వతీ ప్రచేతయతి కేతునా ధియో విశ్వా విరాజతి. ఓం ఐం సదాలంబా సరస్వత్యై నమః. వేదోక్త సువర్ణ దివ్య మంత్రపుష్పం సమర్పయామి. అందరూ కూడా ఆత్మ ప్రదక్షిణ చేసుకోండి. ఉన్న చోటే మీ చుట్టూ మీరు తిరగడాన్ని ఆత్మ ప్రదక్షిణ అంటారు. ఓం యాని కాని చ పాపాని జన్మాంతర కృతాని చ తాని తాని ప్రణశ్యంతి ప్రదక్షిణ పదే పదే. పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవః త్రాహి మాం కృపయా దేవి శరణాగతవత్సలే. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ. తస్మాత్ కారుణ్యభావేన రక్ష రక్ష సరస్వతి. ఓం ఐం సదాలంబా సరస్వత్యై నమః. ఆత్మ ప్రదక్షిణ నమస్కారం సమర్పయామి. అక్షతులు నీళ్ళు వదిలిపెట్టేసేయండి. ఓం యస్య స్మృత్యా చ నామోక్త్యా తపః పూజా క్రియాదిషు న్యూనం సంపూర్ణతాం యాతి సద్యో వందే తమచ్యుతం. మంత్రహీనం క్రియాహీనం భక్తిహీనం సరస్వతి యత్పూజితం మయా దేవి పరిపూర్ణం తదస్తుతే. అనేన వసంత పంచమీ ప్రయుక్త సరస్వతీ పూజనేన భగవతి సర్వాత్మికా శ్రీ శారదాదేవి ప్రీయతాం.